परीक्षायां कति अंकाः भवन्ति? कति अंकाः महोदय? भवान् वदतु। शतं, प्रायः 100 अंकाः भवेयुः। जयश्री भगिनी नमांसि, कथमस्ति? भगिनी श्रूयते? जयश्री भगिनी। आं महोदय कुशली अस्मि। अंकिता भगिनी भवती कथमस्ति? अंकिता भगिनी महोदय परीक्षायाम् आदौ किञ्चित् परीक्षाविषये वदामि। परीक्षायां किं किम् आगन्तुम् अर्हति, किं किम् आगच्छति वा, एवं किमपि अद्य काञ्चित् आलोचनां विधास्यामि। प्रथमं परीक्षायां भविष्यति कानिचन अशुद्धपदानि भविष्यन्ति। कानिचन अशुद्धपदानि भविष्यन्ति। तानि पदानि शुद्धीकृत्य भवतीभिः शुद्धं रूपं लेखनीयम् अस्ति। ज्ञातं वा? आं महोदय। कानिचन अशुद्धपदानि भवन्ति। तानि पदानि शुद्धं कृत्वा तत्र लेखनीयम् अस्ति। ज्ञातम्? पुनः केषाञ्चन शब्दरूपाणां बहुवचनरूपाणि भवन्ति अथवा धातुरूपाणां बहुवचनरूपाणि भवन्ति। तत्र प्रथमायाम् अथवा अर्थात् एकवचने अथवा धातुरूपे चेत् प्रथमपुरुषे किं रूपम् इति लेखनीयम्, अथवा मध्यमपुरुषे किं रूपम्, उत्तमपुरुषे किं रूपम्, एतत् सर्वं लेखनीयम् अस्ति। ज्ञातम्? ज्ञायते वा? हरि ओम्। न श्रूयते महोदय, पुनः एकवारं वदतु। न श्रूयते? नेट्वर्क् तु क्लियर् अस्ति। न श्रूयते वा? श्रूयते महोदय, पुनः एकवारं वदतु। अहम् उक्तवान् कानिचन पदानि भवन्ति, यथा शब्दरूपेषु, यथा अस्ति चिन्तयतु भयङ्करीः। भयङ्करीः तस्य प्रथमाविभक्तौ एकवचने किं रूपम् इति। अतः पदपरिचयं कारयतु। भयङ्करीः का विभक्ति, किं वचनं भविष्यति? चिन्तयतु इत्यस्य गृहिण्यौ पदपरिचयं कारयतु। एवं भविष्यति। तर्हि आदौ किमुक्तवान् अहम्? अशुद्धपदानि शुद्धं कृत्वा तत् शुद्धं रूपं लेखनीयमस्ति। द्वितीयं पदपरिचयः कारणीयः अस्ति। ज्ञातम्? आम्। पदानि भविष्यन्ति, तस्य परिचयं भवतीभिः लेखनीयम् अस्ति। पुनः कानिचन वाक्यानि भवन्ति। तेषां वाक्यानां मध्ये कस्यचित् एकस्य पदस्य अधः
रेखाङ्कनं भवति। रेखाङ्कनं भवति। तस्य रेखाङ्कितस्य पदस्य द्वितीया विभक्तौ तृतीया विभक्तौ वा परिवर्तनं कृत्वा कीदृशं रूपं भवति तत् लेखनीयम्। ज्ञातम्? आं महोदय। चिन्तयतु। अस्ति एषा आह्वयति, एषा इति पदस्य अधः रेखाङ्कनमस्ति। एषा इति पदस्य अधः रेखाङ्कनमस्ति। तस्य द्वितीया विभक्तौ परिवर्तनं कृत्वा किं रूपं भविष्यति? एषा आह्वयति, एषा इति पदस्य अधः रेखाङ्कनमस्ति। उपरि लिखितमस्ति द्वितीया विभक्तौ परिवर्तनं करोतु। तर्हि किं भविष्यति? एताम् आह्वयति खलु इति रूपं भविष्यति न वा? हरि ओम्। आं महोदय। शब्दः स्पष्टं श्रूयते खलु? श्रूयते। श्रूयते। क्लेशः नास्ति खलु? श्रवणे क्लेशः भवति वा? न न। देविका भगिनी, भवती कथमस्ति? इदानीं सम्यक् अस्ति। अहम् अस्वस्था भवामि। अस्वस्था आसीत् वा? ज्वरः अभवत् वा? आम् आम् महोदय। जलवायोः परिवर्तनं भवति इति कारणात् कदाचित् आतपः भवति, कदाचित् वृष्टिर्भवति। इति कारणात् प्रतिगृहं स्थितिः तादृशी अस्ति। इदानीं सम्यक् अस्ति खलु? इदानीम् औषधं स्वीकरोमि इदानीमपि। सावधानतया भवतु। आं महोदय। तर्हि एताम् आह्वयति इति चिन्तयतु। किमपि त्वम् इच्छसि, त्वम् इति पदस्य अधः रेखाङ्कनमस्ति। तत्र किं कर्तव्यं? द्वितीया विभक्तौ परिवर्तनं कर्तव्यमस्ति। किं भविष्यति? त्वम् इच्छसि इति त्वाम् इच्छसि इति भविष्यति खलु? द्वितीया विभक्तौ त्वां भवति। त्वां भवति खलु? ज्ञायते? स्पष्टं? सन्देहः अस्ति वा? सन्देहः अस्ति कुत्रापि? कस्यचिदपि? जयश्री भगिनी ज्ञातवती? अनन्तरं पूर्वम् अहं किम् उक्तवान्? अशुद्धपदानि शुद्धानि कृत्वा कर्तव्यानि सन्ति खलु? इदानीं वाक्यानि अशुद्धानि भवन्ति। तत्र पूर्वं किम् उक्तवान्? तत्र पदानि अशुद्धानि भवन्ति, अत्र वाक्यानि अशुद्धानि भवन्ति। यथा वयं कृतवन्तः खलु? तत्र विभक्तिपरिचय नामकः एकः पाठः अस्माभिः पठितः आसीत् वा? विभक्तिपरिचयः। तत्र अशुद्धपदानि अशुद्धवाक्यानि शुद्धानि कृत्वा अस्माभिः कृतानि न वा? कृतानि खलु? तथैव परीक्षायाम् एवं भविष्यति। वाक्यशुद्धिं करोतु इति, वाक्यशुद्धिं करोतु इति। तर्हि किं भवति? अशुद्धपदानि शुद्धानि कृत्वा लेखनीयमस्ति। अशुद्धपदानि शुद्धानि कृत्वा लेखनीयानि सन्ति। पुनः पदानाम् एकवचनरूपं, द्विवचनरूपं, बहुवचनरूपं, विभक्तौ, प्रथमाविभक्तौ, तृतीयाविभक्तौ, चतुर्थ्यां किं रूपं सर्वं लेखनीयमस्ति। पुनः वाक्यानाम् अधः रेखाङ्कितस्य पदस्य द्वितीयाविभक्तौ परिवर्तनं करोतु। कुत्रचित् अहं वदामि चतुर्थ्यां परिवर्तनं करोतु इति परिवर्तनं करणीयमस्ति। अनन्तरं
वाक्यशुद्धिं करोतु, वाक्यानि शुद्धानि कृत्वा तत्र लेखनीयानि सन्ति। अर्थः स्पष्टः अस्ति? आं महोदय। हम्म, हम्म। पुनः एकं कोष्ठकं भवति, कोष्ठकः नाम ब्रैकेट् भवति, एकं वाक्यं भवति, एकं वाक्यं भवति। वाक्यं भवति। किमस्ति? तथा चिन्तयतु, अहं दर्शयामि। स्क्रीन् दृश्यते खलु? दृश्यते। अस्तु। इदानीं दृश्यते? दृश्यते। अत्र पश्यतु किमस्ति। अहं किम् उक्तवान्, यथा प्रधानमंत्री खलु? हरि ओम्। दृश्यते। किं भविष्यति वाक्यं? प्रधानमंत्री प्रधानमंत्री उज्जयिन्याः पाटलिपुत्रं गच्छति। प्रधानमंत्री उज्जयिन्याः पाटलिपुत्रं गच्छति, एवं खलु? तर्हि एवं कोष्ठकस्थं शब्दं दृष्ट्वा रिक्तस्थानानि पूरणीयानि सन्ति। ज्ञातं? कोष्ठकं नाम अत्र ब्रैकेट्। कोष्ठकस्थानि शब्दानि दृष्ट्वा, कोष्ठकस्थान् शब्दान् दृष्ट्वा रिक्तस्थानानि पूरणीयानि सन्ति। ज्ञातं? स्पष्टं खलु? वाक्यस्य अर्थः भवति महोदय, प्रधानमंत्री उज्जयिनी नगर्याः पाटलिपुत्रं गच्छति। उज्जयिन्याः नगरी इति पदं तु अत्र नास्ति खलु? अहं मीनिंग वदामि। आमामां मीनिंग तदेव अस्ति। उज्जयिनी नगर्याः पाटलिपुत्रं गच्छति। उज्जयिनी থেকে পাটলিপুত্র যাচ্ছে। ज्ञातम्? तर्हि इतोपि किमुच्यते? अनन्तरं किं भविष्यति? अनन्तरं भविष्यति यथा वाक्यं भवति, तत्र उचितां विभक्तिं योजयित्वा वाक्यं करणीयमस्ति। यथा चिन्तयतु, अहं वदामि। दृश्यते खलु? दृश्यते।
एवं भवति वाक्यं विभक्तिं योजयित्वा लिखतु इति। तर्हि किं भवति? सैनिकः सैनिकः शत्रुं शत्रुं हस्तेन ताडयति। हस्तेन ताडयति। एवं सरलं भवति, पत्रम् अतीव सरलं भविष्यति, चिन्ता नास्ति। पुनः लङ् लकारे अथवा विधिलिङ् लकारे किं भवति? रूपाणि भवन्ति वाक्ये, यथा अध्यापकः अपश्यत्। किमस्ति? अध्यापकः अपश्यत्। तो यहाँ पर अत्र किमस्ति? अपश्यत् इति लङ् लकारः अस्ति खलु। एवं लङ् लकारे रूपाणि सन्ति, ततः वर्तमानलकारे अर्थात् लट् लकारे अथवा लोट् लकारे अथवा विधिलिङ् लकारे परिवर्तनं करणीयम् अस्ति। ज्ञातम्? आम्। भवत्यः पञ्चलकारान् जानन्ति खलु। लट्, लोट्, लङ्, विधिलिङ् एवं लिट्। एवं पञ्च लकाराणां ज्ञानमस्ति खलु। पञ्चानां लकाराणां आम् महोदय। भवतीनां ज्ञानमस्ति, अतः तत्रैव परिवर्तनं करणीयम् अस्ति। भवत्यः तुमुन् प्रत्ययं पठितवत्यः? आम्। तर्हि तुमुन् प्रत्यय योगेनापि तत्र नाम अहं तत्र कानिचन रूपाणि दास्यामि, तस्य तुमुन् प्रत्ययेन परिवर्तनं करणीयमस्ति। ज्ञातम्? पुनः किं भविष्यति? एकः विषयः भविष्यति, यथा अस्माकं ग्रामः, अस्माकं विद्यालयः, एवं कश्चित् विषयः भवति। तं विषयम् आश्रित्य भवतीभिः प्रबन्धः रचनीयः अस्ति। भवतीभिः प्रबन्धः रचनीयः अस्ति। पुनः किं भवति? पुनः यथा अहं पाठितवान् खलु, एकां कथां पाठितवान्, ततः आकाङ्क्षाप्रश्नान् भवत्यः निर्माय ततः उत्तरं नाम आदौ आकाङ्क्षाप्रश्नान् लिखतु, तदनन्तरम् उत्तरमपि स्वयं लिखतु। ज्ञातम्? तत्र भविष्यति नाम यथा अहं एकां कथां दास्यामि, एका पङ्क्तिः तत्र भविष्यति। अहं वदिष्यामि, इतः पङ्क्तेः 15 प्रश्नान् आकाङ्क्षाप्रश्नान् विलिख्य तस्य उत्तरं करोतु इति। एवं निर्देशः तत्र भविष्यति। ज्ञातं? 15 वा 10 वा, एवं तत्र प्रश्नाः अपि सम्यक् भवेयुः, उत्तरमपि यथोचितं भवेयुः, तदानीमेव अङ्काः तत्र आगमिष्यन्ति, अन्यथा अङ्कानां कर्तनं भविष्यति। ज्ञातम्? आम् महोदय। एकस्य आकाङ्क्षाप्रश्नस्य तस्य उत्तरस्य च कृते एकाङ्कः भविष्यति। प्रायः अहम् एकां पङ्क्तिं दास्यामि, तस्मात् पङ्क्तेः प्रायः 10 आकाङ्क्षाप्रश्नाः करणीयाः सन्ति भवतीभिः। ज्ञातम्? प्रायः मया ये बिन्दवः प्रोक्ताः, प्रायः प्रतिबिन्दु 10 अङ्काः भवेयुः। प्रबन्धरचनायां 10, पुनः अत्र आकाङ्क्षाप्रश्नकरणे 10, 10, 10, 20। अशुद्धपदानि शुद्धानि कृत्वा तत्र 10, पुनः एकवचनरूपाणि 10, रेखाङ्कित सर्वनामपदस्य
क्रियापदस्य च उत्तमपुरुषे परिवर्तनादिकम् इत्यादिषु 10 वाक्यशुद्धौ 10 कति जातम् षष्टि खलु षष्टिः जातं खलु आं षष्टि महोदय षष्टि जाताः सन्ति अनन्तरं भविष्यति तत्र कोष्ठकस्थं शब्दं दृष्ट्वा रिक्तस्थानानि पूरणीयानि सन्ति तत्र 10 सप्ततिः पुनः यथोचितं तत्र विभक्तिं योजयित्वा रिक्तस्थानं पूरणीयमस्ति तत्रापि 10 अशीतिः पुनः लट् लकारे लङ् लकारे विधिलिङ् लकारे रूपं तत्र 10 नवतिः पुनः तुमुन् रूपं तत्र 10 अशीतिः शतं जातं खलु हाँ महोदय। तत्रापि सन्देहः अस्ति प्रश्नाः तथा भवन्ति यत्र भवत्याः सर्वाः शतमेव प्राप्स्यन्ति ज्ञातम् शतमेव प्राप्स्यन्ति भवत्याः चिन्ता नास्ति तथा सरलं भविष्यति प्रबन्धरचनायां वाक्यानि शुद्धानि कृत्वा लिखतु विचिन्त्य लिखतु समयः भविष्यति प्रायः शताङ्कानां कृते प्रायः होराद्वयं भवति होराद्वयमपि अधिकं भवति खलु 2 घंटा दिले হবে তো आं महोदय हरि ओम हाँ हाँ महोदय। हम्म हम्म होराद्वयं भविष्यति परीक्षायाम् उत्तमतया भवत्यः लिखन्तु वासुदेव महोदय उक्तवान् अस्ति परीक्षायां किं किम् आगमिष्यति इति हरि ओम हरि ओम गतदिवसे अहं वर्गे न स्थिता अतः अहं न जानामि परीक्षाविषये काचित् वाक्यालापम् अभवत् वा न। भवती न जानाति सुपर्णा भगिनी वासुदेव महोदय किमपि उक्तवान् अहं वर्गं न कृतवती महोदय ओहो अस्तु प्रायः इतः परं मम मङ्गलवासरे अपि वर्गः अस्ति खलु तत्र वयम् एकां कथां पठामः स्म वा कथायाः नाम किमासीत् स्मरति वा विस्मृतवत्यः वा सुखदः संवत्सरः सुखदः संवत्सरः कथायां नायकः कः आसीत् उमेशः हम्म? उमेशः उमेशः रमेशः कः उमेशस्य भ्राता भ्राता हम्म
सुदीपा का सुदीपा उमेशस्य रामेशस्य स्त्री आसीत् सुदीपा। विचिन्त्य वदतु। पार्वती स्त्री आसीत्। सुदीपा पुत्री आसीत्। सुदीपा पुत्री। अस्य पुत्री उमेशस्य पुत्री। उमेशस्य पुत्री पार्वत्याः न वा? आम् महोदय। प्रतिमा का प्रतिमा रामेशस्य पत्नी प्रतिमा। रमेशस्य पत्नी। रमेशस्य पत्नी प्रतिमा। यद् यातमासीत् अस्माकं महोदय यत् जातमासीत् अस्माकं पाठः एतावत् जातमासीत् खलु। दृश्यते खलु, स्क्रीन् दृश्यते। दृश्यते। अत्र तर्हि यद् यातमासीत् उमेशः क्षम्यताम् उमेशः तस्य पत्न्याः पार्वत्याः विषये चिन्तयन् आसीत्। सः उमेशः चिन्तयति स्म तस्य पत्नी पार्वती कथं तं परित्यज्य गतवती अस्ति, कथं वा तेषां तस्य गृहस्य स्थितिः आसीत्, तस्य पितरौ कीदृशौ स्तः, पुनः तस्य पत्नी पार्वती सा सरला, सा नाम निरीहा या पार्वती सा इदानीं कीदृशी जाता अस्ति, नाम सा पार्वती इदानीम् एकस्मिन् विद्यालये पाठयति। सा पार्वती इदानीं देशकालज्ञा जाता अस्ति। पूर्वं तु सा देशकालादिविषये अनभिज्ञा आसीत्, परन्तु इदानीं सा देशकालज्ञा अस्ति, व्यवहारकुशला अस्ति। सा इदानीम् अर्थात् सा इदानीं स्मार्ट् अस्ति। स्मार्ट् पूर्वं सा अनस्मार्ट् आसीत्, इदानीं स्मार्ट् अस्ति इति तस्य आशयः। ज्ञातं खलु। इति तस्य पत्न्याः विषये चिन्तयन् उमेशः निद्रावशकः जातः, अर्थात् निद्रायां गतः कः उमेशः। ज्ञातम्। तदनन्तरं किं वदति वयं पश्यामः। अथ अग्रिमे दिवसे सः प्रातः 5 एव समुत्थितः। सः आसीत् वर्षस्य अन्तिमः दिवसः।
स जनन्याः समक्षम् अकस्मादेव समागत्य प्रोवाच मातः अहं पार्वतीं सुदीपाञ्च समानेतुं वाराणसीं गच्छामि इति। जननी तस्य वचनं समाकर्ण्य स्तब्धा इव सञ्जाता। प्रतिमा अपि तस्य वचनं द्वारस्य पृष्ठतः स्थित्वा अशृणोत्। उमेशस्तु निर्णयं कृतवान् एव। भूतकाले आत्मना कृतानां दोषाणां विषये पश्चात्तापः तस्य मानसे समुद्भूता। सः दृढनिश्चयपूर्वकं स्वस्य लक्ष्यम् अवाप्तुम् अग्रेसरः सञ्जातः। एकवारं पठतु। अंकिता भगिनी भवती पठतु। अंकिता भगिनी श्रूयते? न श्रूयते। श्रूयते महोदय। हाँ हाँ पठतु। अथ अग्रिमे प्रातः इव समुत्थितः सः आसीत् वर्षस्य अन्तिमो दिवसः। स जनः समक्षम् अकस्मादेव समागत्य अहं पार्वतीं सुदीपां च समानेतुं वाराणसीं गच्छामि इति। समाकर्ण स्तब्धा इव सञ्जाता। प्रतिमा जननी तस्य स्तब्धा इव सञ्जाता। प्रतिमा अपि तस्य वचनं द्वारस्य पृष्ठतः स्थित्वा अशृणोत्। उमेशस्तु निर्णयं कृतवान् एव। भूतकाले आत्मना कृतानां विषये तस्य मानसे दृढनिश्चयं लक्ष्यम् अवाप्तुम् अग्रेसरः सञ्जातः। अस्तु अस्तु सम्यक्। अथ अग्रिमे दिवसे सः प्रातः 5 वादने एव समुत्थितः। कति वादने समुत्थितः? 5 वादने समुत्थितः। 5 वादने समुत्थितः। अपराह्ने प्रातः वा 5 वादने? प्रातः 5 वादने। प्रातः 5 वादने एव समुत्थितः। कः समुत्थितः? मेषः समुत्थितः। प्रातः 5 वादने सः समुत्थितः। प्रातः 5 वादने समुत्थितः। सः आसीत् वर्षस्य अन्तिमः दिवसः। वर्षस्य कतमः दिवसः? वर्षस्य अन्तिमः दिवसः। वर्षस्य अन्तिमः दिवसः। सः जनन्याः समक्षम् अकस्मात् एव समागत्य प्रोवाच। कस्याः समक्षं प्रोवाच? स जनन्याः समक्षं प्रोवाच। जनन्याः समक्षं प्रोवाच। कः प्रोवाच? उमेशः प्रोवाच।
जनन्याः समक्षम् प्रोवाच कः लकारः अस्ति? कः लकारः? लुङ् लकारो लीट् लकारः अस्ति। कः लकारः अस्ति? लिट् लीट् लकारः अस्ति। कः लकारः? लीट् लकारः अस्ति। लीट् लकारः अस्ति। प्रवाच प्र इति उपसर्गः अस्ति। प्र इति उपसर्गपूर्वकं तत्र वाच ब्रूहि धातु उवाच ऊचतुः ऊचुः एवं रूपाणि भवन्ति। प्रोवाच नाम उक्तवान्। कः उक्तवान्? उमेशः उक्तवान्। काम् उक्तवान्? जननीम् उक्तवान्। काम् उक्तवान्? जननीम् उक्तवान्। जननीम् उक्तवान्। किम् उक्तवान्? मातः अहं पार्वतीं सुदीपाञ्च समानेतुं वाराणसीं गच्छामि। कुत्र गच्छामि? वाराणसीं गच्छामि। वाराणसीं गच्छामि। कां समानेतुं वाराणसीं गच्छामि। पतिं सुदीपाञ्च समानेतुं वाराणसीं गच्छामि इति। जननी तस्य वचनं समाकरणीय स्तब्धा इव संजाता। कीदृशी संजाता? स्तब्धा इव संजाता। का स्तब्धा इव संजाता? उमेशस्य जननी स्तब्धा इव संजाता। जननी उमेशस्य वचनं समाकरणीय स्तब्धा इव संजाता। उमेशस्य वचनं किमासीत्? पतिं सुदीपाञ्च समानेतुं स वाराणसीं गच्छति। पार्वतीं सुदीपाञ्च आनेतुम् अथवा समानेतुं सः उमेशः वाराणसीं गच्छति इति समाकरणीय उमेशस्य जननी स्तब्धा इव संजाता। नाम मम यः पुत्रः कदाचिदपि मम उपरि किमपि न वदति स्म, अद्य हठादेव अकस्मादेव तस्य किं जातं यत् सः आगत्य मम समक्षं वदति, हे मातः अहं पार्वतीं सुदीपाञ्च आनेतुं गमिष्यामि इति श्रुत्वा तस्य जननी स्तब्धा इव संजाता। ज्ञातम्? प्रतिमा अपि तस्य वचनं द्वारस्य पृष्ठतः स्थित्वा अशृणोत्। कस्य पृष्ठतः? द्वारस्य पृष्ठतः। का अशृणोत्? प्रतिमा अशृणोत्। प्रतिमा अशृणोत्। रामस्य पत्नी प्रतिमा अशृणोत्। उमेशस्तु निर्णयं कृतवान् एव। कः निर्णयं कृतवान्? उमेशः निर्णयं कृतवान्। उमेशः निर्णयं कृतवान्। भूतकाले आत्मना कृतानां दोषाणां विषये पश्चात्तापः तस्य मानसे समुद्भूता। चिन्तयतु, परीक्षायां केवलम् एवं न लेखनीयम्। प्रश्नाः, आकाङ्क्षाप्रश्नाः सर्वाभ्यः विभक्तिभ्यः भवेयुः। यथा यदि काचित् लिखति एवं यथा जननी तस्य वचनं समाकर्ण्य स्तब्धा इव संजाता। का स्तब्धा इव संजाता? जननी संजाता। का अशृणोत्? प्रतिमा अशृणोत्। कः निर्णयं कृतवान्? एवं न,
अत्रापि अस्ति खलु कुत्रचित् केवलं कर्ता एवं क्रियापदं योजयित्वा प्रश्नाः भवन्ति चेत् अङ्कानां कर्तनं भविष्यति। आकाङ्क्षाप्रश्नाः मम तत्र या पङ्क्तिः भविष्यति तत्र तस्याः पङ्क्तेः प्रश्नाः अपि तादृशाः भवेयुः यत्र सर्वाभ्यः विभक्तिभ्यः प्रश्नाः यथा स्युः तादृशी एव पङ्क्तिः अस्माकं तत्र भविष्यति। ज्ञातम्? परीक्षायां तादृशी पङ्क्तिः भविष्यति यस्याः पङ्क्तेः वयं तत्र सर्वाभ्यः विभक्तिभ्यः प्रश्नान् कर्तुं शक्नुमः। ज्ञातम्? आम् महोदय। अनन्तरं किमुच्यते? अनन्तरमुच्यते उमेशस्तु निर्णयं कृतवान् एव भूतकाले आत्मना कृतानां दोषाणां विषये पश्चात्तापः तस्य मनसि समुद्भूता। अर्थात पूर्वम् अहम् एतावत् कालं यावत् पार्वतीं सुदीपां च न आनीय अहम् अतीव प्रमादं मम पश्चात्तापः जायते इति तस्य पश्चात्तापः भवति। सोच अनुशोचना হচ্ছে যে আমি আমার স্ত্রী এবং পুত্রীকে এতদিন ধরে আনতে যাইনি। अतः स दृढनिश्चयपूर्वकं स्वस्य लक्ष्यम् अवाप्तुं नाम प्राप्तुम् अव इति उपसर्गपूर्वकम् अपधातु आप्नोति आप्नुतः आप्नुवन्ति अवयुक्त आप्नोति अवाप्नोति अत्र उपसर्ग तुमुन् प्रत्यय अस्ति अवयुक्त आप धातुः तुमुन् प्रत्यय योगे रूपम् अवाप्तुम् इति। ज्ञातम्? अवाप्तुम् अग्रेसरः जातः। ज्ञातम्? हरि ओम्। आम् महोदय ज्ञातवती। अनन्तरं किमस्ति? सप्तानां वर्षाणाम् अनन्तरम् अत्र स्पेलिङ्ग् मिस्टेक् अस्ति। अनन्तरं श्वशुरालयं प्रति गमनं तत्कृते विचित्रमिव प्रतीयते स्म। न जाने किं भविष्यति इति चिन्ता तस्य अत्रापि स्पेलिङ्ग् मिस्टेक् अस्ति। तस्य मनसि इदानीं कथञ्चिदपि घृणाभावः तिरस्कारभावना च न बभूव। स पत्नीं पार्वतीं पुत्रीं सुदीपां च समानेतुम् आतुरः इव प्रावर्तत। यात्रासमयेऽपि तस्य चित्ते निरन्तरं पार्वत्याः सुदीपायाश्च मुखाकृतिरेव नृत्यति स्म। एकवारं पठतु जयश्री भगिनी। देविका भगिनी पठितुं शक्यते वा? हरि ओम्। श्रूयते खलु? भवती पठतु एकवारम्। अनन्तरं श्वशुरालयं प्रति गमनं तत्कृते विचित्रमिव प्रतीयते स्म। न जाने
किं भविष्यति इति चिन्ता तस्य मनसि इदानीं कथञ्चिदपि घृणाभावः तिरस्कारभावना च न बभूव। सः पत्नीं पार्वतीं पुत्रीं सुदीपां च समानेतुम् आतुरः इव प्रावर्तत। यात्रासमये अपि तस्य चित्ते निरन्तरं पार्वत्याः सुदीपायाश्च मुखाकृतिरेव नित्यति स्म। सप्तानां वर्षाणाम् अनन्तरं श्वशुरालयं प्रति गमनं तत्कृते विचित्रमिव प्रतीयते स्म। कीदृशं प्रतीयते स्म? विचित्रमिव प्रतीयते स्म। अर्थात् सप्तवर्षाणि यावत् स स्वस्य श्वशुरालयं न गतवान् अस्ति। इदानीं स सप्तवर्षानन्तरं गच्छति इति तस्य कृते विचित्रमिव प्रतीयते। न जाने किं भविष्यति इति चिन्ता तस्य मनसि इदानीं इति चिन्ता तस्य अस्तु ज्ञातम्। न जाने किं भविष्यति इति चिन्ता तस्य। कस्य चिन्ता? एषस्य चिन्ता। इदानीं किं चिन्तयति? अहम् इदानीं श्वशुरालयं गच्छामि, परन्तु मम पत्नी मम पुत्री मया सह आगच्छति न वा इति तस्य चिन्ता। अथवा अहं तत्र गच्छामि, मम श्वशुरगृहस्थाः जनाः मां कथं गृह्णन्ति इत्यपि चिन्ता तस्य मनसि अस्ति। कस्य मनसि अस्ति? उमेशस्य मनसि अस्ति। तस्य मनसि इदानीं कथञ्चिदपि घृणाभावः तिरस्कारभावना च न बभूव। कस्य मनसि? उमेशस्य मनसि कथञ्चिदपि घृणाभावः तिरस्कारभावना च न बभूव। तिरस्कारभावना च तस्मिन् स इदानीं सानन्दं गच्छति। अर्थात् मम अद्य सप्तवर्षानन्तरं मया सह मम पुत्र्याः पत्न्याः च सम्मेलनं भविष्यति, मम वार्तालापः भविष्यति इति सानन्दं स कुत्र गच्छति? स्वश्वशुरालयं गच्छति। तदानीं तस्य मनसि कस्यचिदपि घृणाभावस्य तिरस्कारभावनायाः वा तत्र समावेशः न भवति। ज्ञातम्? स पत्नीं पार्वतीं पुत्रीं सुदीपां च समानेतुम् आतुरः इव प्रावर्तत। कीदृशः इव प्रावर्तत? आतुरः इव नाम किमुच्यते? पागलेर मतो আর কি। ঠিক আছে, মানে দেখার জন্য উৎসুক। বস্তুত আতুরः अस्य अर्थः হচ্ছে रोगी विकार विकृत व्याधित अपटु इत्यादि और अर्थ। ठीक है, এখানে মানে अत्र प्रमादवत् आतुरः इव प्रावर्तत। कः? उमेशः। यात्रा समये अपि तस्य चित्ते निरन्तरं पार्वत्याः सुदीपायाश्च मुख्याकृतिरेव नृत्यति स्म। यात्रा समये अपि यदा सा गच्छति तदानीमपि निरन्तरम् अनवरतं तस्य चित्ते तस्य मनसि पार्वत्याः सुदीपायाश्च मुखाकृतिरेव नृत्यति स्म। नृत्यति स्म? मुखाकृतिः इव नृत्यति स्म। मुखाकृतिरेव नृत्यति स्म। कस्याः मुखाकृतिः?
पार्वत्याः सुदीपायाश्च मुखाकृतिरेव नृत्यति स्म। पार्वत्याः सुदीपायाश्च मुखाकृतिरेव नृत्यति स्म। न जाने तौ मां परिचेष्यतः वा न वा। सुदीपा तु जनकमपि मां परिचेतुं कथमपि न शक्नुयात्, यतः किञ्चित् स्मृतिज्ञानलब्धेः अनन्तरं तु मया कदाचिदपि अहं न दृष्टः एव। इति कः चिन्तयति? उमेशः चिन्तयति। कः चिन्तयति? उमेशः चिन्तयति। उमेशः किं चिन्तयति? न जाने अहं न जानामि। तौ नाम कौ? सुदीपा पार्वती सुदीपाश्च। पार्वती सुदीपा च मां नाम उमेशं परिचेष्यतः वा न वा, अर्थात माम् अवगन्तुम् अर्हतः न वा, मां ज्ञातुं मां परिचेतुं शक्नुतः न वा, অর্থাৎ আমাকে চিনতে পারবে কি পারবে না, এই চিন্তা করে। সে চিন্তা কি করছে? সুদীপাতু জনকমপি মাম পরিচেতুম কথমপি ন শক্নুয়াৎ। सुदीपातु अर्थात उमेश सुदीपा का उमेशस्य पुत्री उमेशस्य पुत्री सुदीपा तु जनकमपि माम् अर्थात अहं तस्याः जनकः अस्मि। जनकमपि माम् परिचेतुं ज्ञातुं कथमपि न शक्नुयात्। कथं न शक्नुयात् इति अग्रे वदति। किं वदति? यतः किंचित स्मृतिज्ञानलब्धेः अनन्तरं तु तया कदाचिदपि अहं न दृष्टः एव। यतः यस्मात् किंचित स्मृतिज्ञानलब्धेः अनन्तरम् अर्थात तस्याः ज्ञानप्राप्तेः अनन्तरं, মানে কিছুটা তার জ্ঞান এসেছে এই সময়ে, तु मया कदाचिदपि तया अर्थात तया नाम कया उमेशया तया नाम सुदीपया, तया सुदीपया कदाचिदपि अहं न दृष्टः। तत्र दृष्टः इत्यत्र कः प्रत्ययः अस्ति? प्रत्ययः अस्ति। प्रत्ययः अस्ति। अतः इदं वाक्यं कस्मिन् वाच्ये अस्ति? कर्मणि वाच्ये। कर्मणि वाच्ये अथवा कर्मवाच्ये अस्ति न वा? अनन्तरम् इत्यस्य योगे तु पञ्चम विभक्ति भवति। परन्तु अहं न दृष्टो, अहं दृष्टो, अहं प्रथमाया तया अहं न दृष्टः अर्थात सा मां न दृष्टवती। सा मां न दृष्टवती। त्वया दृष्टा एव हमें। अत्र स्त्रीलिङ्गे अत्र चिन्तयतु वाक्यं किमस्ति? तया अहं न दृष्टः। अत्र अहं पदेन कः अस्ति? उमेशः पुंलिङ्ग दृष्टः। इदं वाक्यं कस्मिन् वाच्ये अस्ति? कर्मणि वाच्ये। कर्मवाच्ये अस्ति। अत्र अहं किं करोमि? कर्तृवाच्ये रूपान्तरं करोमि। कस्मिन् वाच्ये रूपान्तरं करोमि? कर्तृवाच्ये। तया इति किं भविष्यति? सा। तया इत्यत्र किं भविष्यति? सा। सा पदेन का? सुदीपा। अहम् इत्यत्र का विभक्तिरासीत्? प्रथमा।
अस्य परिवर्तनेन का विभक्तिरागमिष्यति? माम द्वितीया माम्। माम न दृष्टवती। मां न दृष्टवती। ज्ञातं वा? आम्। यतः अत्र कर्मवाच्ये अस्ति, कर्मवाच्ये इत्यत्र कर्म किमस्ति? अहम्। अहम् अहम् उमेशः। उमेशः कस्मिन् लिङ्गे अस्ति? पुंलिङ्गे। पुंलिङ्गे। अतः दृष्टः इत्यत्र किं भविष्यति? पुंलिङ्गे भविष्यति। यदि वाक्यम् एवं स्यात्, सः पदेन उमेशः, उमेशः मां पदेन का सुदीपा, मां न दृष्टवान्। त्रिवाक्यं किं स्यात्? तेन, खलु? तेन अहम् अहम् दृष्टा न दृष्टा। तेन अहं न दृष्टा। ज्ञातं वा? अर्थः स्पष्टः अस्ति? तत्र क्लेशः सन्धिः अस्ति वा? नास्ति खलु? सन्देहः नास्ति। धन्यवादः। शोभनं, साधु। इदानीं यदा सः श्वशुरालयं प्राप्तवान्, वदतु। एका समस्या अस्ति, अनन्तरम् इत्यस्य योगे पञ्चम विभक्ति भवति। अनन्तरम् उपरि एकं वाक्यम् अस्ति, तत्र एकवारं पश्यतु महोदय। अनन्तरं योगे पञ्चमी इति तु नियमः नास्ति खलु? अनन्तरं योगे नियमः नास्ति। किं सूत्रमस्ति? सूत्रं तु अहं विस्मृतवती, परन्तु अहं दृष्टवती एकस्मिन् स्थाने अनन्तरम् इत्यस्य प्रयोगे पञ्चम विभक्तिः भवति। एवं षष्टिरपि भवितुमर्हति खलु? पञ्चमी तु भवति। तदा गृहात् अनन्तरं विवक्षानुसारं भवति खलु? गृहात् अनन्तरं, बाड़िর থেকে পরে। महोदय। ग्रामात् अनन्तरं। अत्र तु षष्ठ्यं स्मृतिज्ञानलब्धेः अनन्तरं, स्मृतिज्ञानलब्धेः परे। उपरि किं वाक्यमस्ति? उक्तवती खलु? अस्तु, पश्यामः। यदा सः श्वशुरालयं प्राप्तवान् तदा सायंकालिनः 5:00 श्वशुरालये च तम् एवम् अकस्मादेव समागतं विलोक्य सर्वे आश्चर्यसमन्विताः आसन्। पूर्वसूचनां विनैव तस्य एवं विधस्य समागमनस्य किं प्रयोजनम् इति चिन्तयन्तः सर्वे स्वकीयमानसे नानाप्रकारकम् अनुमानं विदधति स्म। तस्य वृद्धा श्वश्रुः गृहाङ्गणे खट्वायां समुपविष्टा आसीत्। मेषः तस्याः चरणस्पर्शं विधाय तस्याः समक्षमेव आसन्दिकायाम् उपविष्टवान्। किञ्चित् मौनानन्तरं कुशलक्षेमवृत्तान्तः प्रारब्धः। सुपर्णा भगिनी एकवारं पठतु।
आएगा, ठीक है। यदा सः इत्यतः हम्म। यदा सः श्वशुरालयं प्राप्तवान् तदा सायंकालीनः पञ्चवादनसमयः। श्वशुरालये च तम् एवम् अकस्मादेव समागतं विलोक्य सर्वे आश्चर्यसमन्विताः आसन्। पूर्वसूचनां विना एव तस्य एवंविधस्य समागमनस्य किं प्रयोजनम् इति चिन्तयन्तः सर्वे स्वकीयमानसे नानाप्रकारकम् अनुमानं विदधति स्म। तस्य वृद्धा श्वश्रूः गृहाङ्गणे खट्वायां समुपविष्टा आसीत्। उमेशः तस्याः चरणस्पर्शं विधाय तस्याः समक्षमेव आसन्दिकायाम् उपविष्टवान्। किञ्चित् मौनानन्तरं कुशलक्षेमवृत्तान्तः प्रारब्धः। हम्म। इतः परं पठामि वा? हम इदानीं पठामि एतत् अर्थं। यदा सः श्वशुरालयं प्राप्तवान्, कः प्राप्तवान्? उमेशः प्राप्तवान्। उमेशः प्राप्तवान्। तदा सायङ्कालीनः पञ्चवादनः समयः। कः समयः? सायङ्कालीनः सायङ्कालीन पञ्चवादनसमयः। सायङ्कालीनः पञ्चवादनः समयः। कति वादनमासीत् तदा? पञ्चवादनमासीत्, खलु? श्वशुरालये च तम् एवम् अकस्मादेव समागत्य विलोक्य सर्वे आश्चर्यसमन्विताः आसन्। श्वशुरालये तम् अकस्मादेव समागतं विलोक्य, कं विलोक्य? उमेशं उमेश विलोक्य उमेशं विलोक्य सर्वे आश्चर्यसमन्विताः आसन्। सर्वे कीदृशाः आसन्? आश्चर्यसमन्विताः आसन्। आश्चर्यसमन्विताः आसन् अर्थात् यः पुरुषः 7 वर्षं यावत् स्वशुरालयं नागतवान्, सः 7 वर्षानन्तरम् अकस्मादेव न किमपि पूर्वसूचनां सः दत्तवान्, परन्तु अकस्मादेव सः आगतवान् अस्ति। अतः सर्वे तं दृष्ट्वा आश्चर्यचकिताः अभवन्। ज्ञातम्? किं वदति? पूर्वसूचनां विनैव तस्य एवं विधस्य समागमनस्य किं प्रयोजनम् इति चिन्तयन्तः सर्वे स्वकीयमानसे नानाप्रकारकम् अनुमानं विदधति स्म। अर्थात् स्पष्ट अस्ति? अर्थात् पूर्वसूचनां न दत्त्वा अकस्मादेव सः आगतवान् अस्ति। तस्य एकं क्षणम्। आम्,
तदनु पूर्वसूचनां विनैव तस्य एवं विधस्य समागमनस्य किं प्रयोजनम् इति चिन्तयन्तः सर्वे स्वकीयं मनसे नाना प्रकारकम् अनुमानं विधत्ते स्म। अर्थः स्पष्टः अस्ति? कुत्रापि क्लेशः अस्ति वा? हेलो हेलो, हरि ओम्। क्लेशः नास्ति महोदय। न महोदय। इति चिन्तयन्तः सर्वे स्वकीयमानसे नानाप्रकारकम् अनुमानं विदधति स्म। तस्य वृद्धा श्वश्रुः गृहाङ्गणे खट्वायां समुपविष्टा आसीत्। का समुपविष्टा आसीत्? तस्य वृद्ध्याः श्वश्रुः श्वशुरः, श्वश्रुः माने शाशुरी। श्वश्रुः नाम कः? शाशुरी। कुत्र उपविष्टा आसीत्? खट्वायां समुपविष्टा आसीत्। गृहाङ्गणे खट्वाय। गृहाङ्गणे खट्वायाम्। अर्थः स्पष्टः अस्ति? महोदय। तस्य वृद्धा श्वश्रुः गृहाङ्गणे खट्वायां समुपविष्टा आसीत्। उमेशः तस्याः चरणस्पर्शं विधाय तस्याः समक्षमेव आसन्दिकायाम् उपविष्टवान्। कस्याः चरणस्पर्शं विधाय? श्वश्रोः चरणस्पर्शं विधाय तस्याः समक्षमेव आसन्दिकायाम् उपविष्टवान्। अर्थः स्पष्टः अस्ति? आम् महोदय। आसन्दः इत्यपि भवति, आसन्दिका इति भवति। तत्र स्वार्थे प्रायः कप्रत्ययः अस्ति। आसन्दिका इति न, आसन्दी इत्यपि भवति। आसन्दी नाम तत्र भवति खलु क्षुद्रखट्वा। क्षुद्रखट्वा इत्यस्य विषये आसन्दी इति प्रयोगः भवति। ज्ञातं? किञ्चित् मौनानन्तरं कुशलक्षेमवृत्तान्तः प्रारब्धः। कः प्रारब्धः? कुशलक्षेमवृत्तान्तः प्रारब्धः। ज्ञातम्? अनन्तरं तदानीमेव एका 8 वर्षीया कुसुमकलिके एव कोमला सुन्दरी बालिका तं प्रणम्य तस्य पुरतः एव निश्चक्राम। उमेशः ज्ञातवान् यत् एषा प्रायः सुदीपा एव वर्तते। स विचारयति स्म यत् स्वकीयायै सुतायै अपि अहं कथम् अपरिचितः इव अज्ञातः इव वा अभवम् इति। तदानीमेव एका 8 वर्षीया, कति वर्षीया? 8 वर्षीया कुसुमकलिकेव कोमला। कीदृशी कोमला? कुसुमकलिकेव कोमला। फुलेर कुड़ी। कुसुम म्हणजे फुल, फुलेर कुडीर मतो आहे। कोमला कीदृशी? कोमला सुंदरी बालिका तं प्रणम्य। कं प्रणम्य? उमेशं प्रणम्य तस्य पुरतः। कस्य पुरतः? उमेशस्य पुरतः एव निश्चक्राम। चक्राम এখানেও লিট লকার আছে। নিশ্চক্রাম মানে চলে গেল। বুঝতে পেরেছো? ক্রম ধাতু আছে। এখানে লিট লকারের প্রয়োগ হচ্ছে কেন আমি বুঝতে পারছি না। হ্যাঁ, স্যার এখানে লিট লকারের প্রয়োগ হচ্ছে কেন আমি বুঝতে পারছি না। নিশ্চয়, এটা তো গল্প, তাই না? গল্পকে তো লিট লকারের প্রয়োগ তো ইসে হয়, তো মানে পরোক্ষে। পরোক্ষে হয়। ঠিক আছে,
এই গল্প এটা তো একটা গল্প, অতীতকাল সামান্য এখানে আমরা তো দেখতে পাচ্ছি কি, আমাদেরকে দৃষ্টিগোচর হয়েছে কিছুই? না না না, গল্পকারেরও কল্পনা না এটা। গল্প হলেই মনে হয় লিড লকারের প্রয়োগ করতে হবে। হ্যাঁ, মানে লিড লকারে প্রয়োগ করতে হবে এমন নেই, তবে করলেও করতে পারি আমরা, ওটা তো আমাদের প্রত্যক্ষ নয় না, পরোক্ষই তো। নিশ্চক্রাম ক্রম পাদ বিক্ষেপে নামে একটি ধাতু আছে, তো তারই এখানে নিস একটা উপসর্গ আছে, দিয়ে লিট লকারের রূপ হয়েছে নিশ্চক্রাম। उमेशः ज्ञातवान् यत् एष कः ज्ञातवान्? एषः ज्ञातवान्। एषः ज्ञातवान् एषा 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 का? बालिका। एषा सुदीपा, ईशा बालिका है। बालिका सुंदरी बालिका, अथवा एषा एषा हाँ कोमला कुसुमकुलिकी वर्षीया, हाँ। सुंदरी बालिका प्रायः सुदीपा एव वर्तते। का एव वर्तते? सुदीपा एव वर्तते। सुदीपा एव वर्तते हि। सा विचारयति स्म यत् स्वकीयायै सुतायै अपि अहं। कः विचारयति? एषः विचारयति स्म स्वकीयायै सुतायै अपि अहम् अपरिचितः इव। कीदृशः इव? अज्ञातः इव वा? कीदृशः इव वा? অভবম। আমি আমার নিজের কন্যার কাছেও কি হয়ে গেছি? অপরিচিত, অজ্ঞাত মতো হয়ে গেছি। জ্ঞাতম तस्मिन्नेव काले तस्य पत्नी पार्वती अपि स्वविद्यालयात् प्रत्यागतवती। मातुः समक्षम् उपविष्टं पतिम् उमेशं विलोक्य सा तु हतप्रभेव सञ्जाता। तस्याः मुखमण्डले तदानीम् आश्चर्यमिश्रितप्रसन्नतायाः भावः, चक्षुषोश्च चमत्कृतिविशेषः च स्पष्टमेव परिलक्ष्यते स्म। उमेशेन अनुभूतं यत् या पूर्वं काचित् दुर्बला असहज स्वभावा च प्रतीयते स्म, तस्याः आनने इदानीं दृढताभावः, दृढनिश्चयः, शक्तचित्तता चैव द्योतन्ते इति। तस्मिन्नेव काले तस्य पत्नी, कस्य पत्नी? उमेशस्य पत्नी पार्वती स्वविद्यालयात् प्रत्यागतवती। कुतः प्रत्यागतवती? स्वविद्यालयात् प्रत्यागतवती। स्वविद्यालयात् प्रत्यागतवती। मातुः समक्षं, कस्याः समक्षं? मातुः समक्षम् उपविष्टं पतिम् उमेशं विलोक्य। कं विलोक्य? पतिम् उमेशं विलोक्य। पतिम् उमेशं विलोक्य सा तु का? सा का? पार्वती हतप्रभेव सञ्जाता। कीदृशी सञ्जाता? हतप्रभेव सञ्जाता। हतप्रभा इव सञ्जाता। तस्याः मुखमण्डले, कस्याः मुखमण्डले? पार्वत्याः तदानीं, कदा? तदानीं नाम कदा? तस्मिन् समये तस्मिन्नेव काले पतिं विलोक्य, उमेशां विलोक्य आश्चर्यमिश्रितप्रसन्नतायाः भावः। कीदृशः भावः? आश्चर्यमिश्रितप्रसन्नतायाः भावः। चक्षुषोश्च चमत्कृतिविशेषः च स्पष्टमेव परिलक्ष्यते स्म। अर्थः स्पष्ट अस्ति? आं महोदय। उमेशेन अनुभूतं। केन अनुभूतं? उमेशेन उमेशेन अनुभूतं यत्
या पूर्वं काचित् दुर्बला असहज स्वभावा च प्रतीयते स्म। या नाम का? या पार्वती। पार्वती। या पार्वती पूर्वं काचित् दुर्बला, कीदृशी? दुर्बला असहज स्वभावा, कीदृशी? दुर्बल असहज स्वभावा असहज स्वभावा च प्रतीयते स्म। तस्याः आनने, कस्याः आनने? पार्वत्याः पार्वत्याः आनने इदानीं दृढता शक्तचित्तता चैव द्योतन्ते। ज्ञातम्? দৃঢ়নিশ্চয়ः শক্তচিত্ততা চৈব দ্যোতন্তে। দেখা যাচ্ছে তার মধ্যে আজ দৃঢ় ভাব, দৃঢ় নিশ্চয় এবং একজন শক্তি সম্পন্ন যে প্রতিভা, শক্তিমান, শক্তি সম্পন্ন প্রতিভার দ্যোতন্তে প্রকাশ আমি দেখতে পাচ্ছি। বুঝতে পেরেছো? किंचित कालानन्तरं गृहे पार्वत्याः प्रकोष्ठं प्रविश्य कामपि भूमिकां विनैव स्मयमानः सः पार्वतीं स्पष्टतया प्रोक्तवान्, अहं त्वां गृहं प्रति नेतुमेव इह आगतः अस्मि। किं स्वगृहं प्रति त्वम् आगच्छेः? पार्वती गाम्भीर्यं धृत्वा प्रोक्तवती, 7 वर्षेषु व्यतीतेषु इदानीं कथमस्माकं स्मरणं समागतम्? उमेशः प्रत्युवाच, अधुना किंचिदपि तर्क वितर्कः ननु न च किन्तु परन्तु वा न चलिष्यन्ति। त्वया तु मया समं स्वकीयं श्वशुरालयं प्रति प्रस्थातव्यम् एव। अस्माभिः मूर्खतायां बहु हापितम्। नववर्षस्य प्रथमो दिवसः प्रारब्धो भविष्यति। विगतं सर्वं विस्मरणपथे निक्षिप्य वयं नवीनं जीवनं प्रारप्स्यामहे। पार्वती चिन्तितवती यत् प्रायः परमेश्वरेण मम प्रार्थना श्रुता स्वीकृता च। नवीनं वर्षं निमित्तीकृत्य मत्कृते प्रसन्नता पारावरं प्रहर्षतायाः उपहारान् च प्रयच्छन् स द्वारी समुपस्थितो वर्तते। ज्ञातं? पठतु। का पठति इदानीं? हरि ओम्। अहं पठामि किम्? पठतु तर्हि। तस्मिन्नेव काले तस्य पत्नी पार्वती अपि स्वविद्यालयात् प्रत्यागतवती। मातुः समक्षम् उपविष्टं पतिम् उमेशं विलोक्य सा तु हतप्रभव सञ्जाता। तस्याः मुखमण्डले तदानीम् आश्चर्यमिश्रितप्रसन्नतायाः भावः, चक्षुषश्च चमत्कृतिविशेषः च स्पष्टमेव परिलक्ष्यते स्म। उमेशेन अनुभूतं यत् या पूर्वं काचित् दुर्बला असहज स्वभावा च प्रतीयते स्म, तस्याः आनने इदानीं दृढताभावः, दृढनिश्चयः, शक्तचित्तता चैव द्योतन्ते इति। किञ्चित् कालानन्तरं गृहे पार्वत्याः प्रकोष्ठं प्रविश्य कामपि भूमिकां विना एव स्मयमानः सः पार्वतीं स्पष्टतया प्रोक्तवान्, अहं त्वां गृहं प्रति नेतुमेव इह आगतः अस्मि। किं स्वगृहं प्रति त्वम् आगच्छेः?
पार्वती गाम्भीर्यं धृत्वा प्रोक्तवती सप्तसु वर्षेषु व्यतीतेषु इदानीं कथम् अस्माकं स्मरणं समागतम्। मेषः प्रत्युवाच अधुना कश्चिदपि तर्कवितर्कः ननु न च किन्तु परन्तु वा न चलिष्यन्ति। त्वया तु मया समं स्वकीयं श्वशुरालयं प्रति प्रस्थातव्यम् एव। अस्माभिः मूर्खतायां बहु हापितम्। नववर्षस्य प्रथमदिवसः प्रारब्धो भविष्यति। विगतं सर्वं विस्मरणपथे निक्षिप्य वयं नवीनं जीवनं प्रारप्स्यामहे। पार्वती चिन्तितवती यत् प्रायः परमेश्वरेण मम प्रार्थना श्रुता स्वीकृता च। नवीनं वर्षं निमित्तीकृत्य मत्कृते प्रसन्नता पारावारं प्रहर्षतायाः उपहारान् च प्रयच्छन् सः द्वारि समुपस्थितो वर्तते इति। अस्तु, किं वदति पश्यामः। किञ्चित् कालानन्तरं गृहे पार्वत्याः प्रकोष्ठं प्रविश्य कामपि भूमिकां विनैव स्मयमानः सः पार्वतीं स्पष्टतया प्रोक्तवान्। गृहे पार्वत्याः प्रकोष्ठं प्रविश्य, कस्याः प्रकोष्ठं प्रविश्य? पार्वत्याः प्रकोष्ठं कामपि भूमिकां विनैव, कां विना, भूमिकां विना एव कामपि भूमिकां विनैव स्मयमानः सः। कीदृशः सः? स्मयमानः सः। स्मयमानः नाम किम्? एकः धातुः अस्ति स्मिङ् स्मृतहसने अथवा ईषदहसने। स्मिङ् धातु स्मयमानः, स्मयते इति रूपं भवति। तर्हि स्मयमानः माने नाम किञ्चित् स्मितहास, स्मितहासः है ना, কিছুটা হাসা, অল্প হেসে, হা করে হাসা নয় আর ইয়ে করে হাসা নয়, না অল্প হাসি মুখে। যেটা বস্তু আমরা ফটো তোলার সময় দিই। चित्रग्रहणकाले वयं यस्य हसनस्य धारणं कुर्मः अथवा यत् हसनं धारयामः, एवं हसमानः स्मयमानः सः पार्वतीं स्पष्टतया प्रोक्तवान्। कः प्रोक्तवान्? उमेशः कां प्रोक्तवान्? पार्वतीं प्रोक्तवान्। अहं त्वां गृहं प्रति नेतुमेव इह आगतः अस्मि। अहं कः? अहं उमेशः त्वां कां पार्वती सुदितं च गृहं प्रति, कुत्र? गृहं प्रति नेतुमेव इह आगतः अस्मि। कुत्र आगतः अस्मि? श्वशुरालयम् आगतः अस्मि। किं स्वगृहं प्रति त्वम् आगच्छेः? किं स्वगृहं प्रति त्वम् आगच्छेः? कः लकारः अस्ति? विधिलिङ् लकारः। तस्मिन् अर्थे अस्ति সম্ভাবনার্থে। সম্ভাবনার্থে अस्ति। তুমি কি আমার সঙ্গে আমার বাড়ি যাবে? কিম স্বগৃহম, তুমি কি নিজের বাড়ি যাবে? কিম স্বগৃহম প্রতি ত্বম আগচ্ছেহ, তুমি কি আসবে? পার্বতী গাম্ভীর্যং ধৃত্বা প্रोक्तवती।
का प्रोक्तवती पार्वती प्रक्तवती कीदृशी भूत्वा प्रोक्तवती कीदृशं भूत्वा गाम्भीर्यं कृत्वा प्रोक्तवती गाम्भीर्यं कृत्वा प्रोक्तवती सप्तसु वर्षेषु व्यतीतेषु इदानीं कथमस्माकं स्मरणमागतम् अर्थ स्पष्ट अस्ति 7 বছর কেটে গেল আজ তোমার মনে পড়লো उमेशः प्रत्युवाच उमेशः प्रत्युवाच कः प्रत्युवाच मेषः तत्त्ववादी प्रत्युवाच इत्यत्र कः लकारः अस्ति लीट् लकारः अस्ति लकारः अस्ति अस्ति प्रत्युवाच प्रति इति उपसर्गः अस्ति कः उपसर्गः प्रति इति उपसर्गः अस्ति प्रति इति उपसर्गः अस्ति ज्ञातम् आम् अनन्तरं किं वदति इदानीं किं वदति अहम् अधुना किञ्चिदपि तर्कवितर्कः ननु न च किन्तु परन्तु वा न चलिष्यन्ति মানে এখন এর মানে কিছু তর্ক বিতর্ক চলবে না হ্যাঁ কিন্তু পরন্তু ইত্যাদি অনেক কিছু চলবে त्वया तु मया सम स्वकीयं শ্বশুরালয়ं प्रति प्रस्थातव्यम् एव त्वया नाम कया पार्वत्या पार्वत्या त्वया इत्यत्र प्रथमविभक्तौ किं रूपम् तृतीया एकवचनं रूपम् तृतीयान्तम् एकवचनं शब्दः कः किं महोदय त्वया इति मूलः शब्दः कः युष्मत् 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 शब्दः कः शब्दः युष्मत् शब्दः युष्मत् शब्दः इदानीं किं वदति अस्माभिः मूर्खतायां बहु हापितं हापितं नाम का धातुः महोदय का धातुः न जानामि महोदय ओहा त्यागे इति एकः धातुः अस्ति ओहा त्यागे हा धातुः नाम त्याग ओहा त्यागे हापितं नाम बहु नाशितं মানে আমাদের এই মূর্খতার কারণে অনেক কিছুই ক্ষতি হয়ে গেছে अर्थः स्पष्टः अस्ति नववर्षस्य प्रथमो दिवसः प्रारब्धो भविष्यति विगतं सर्वं विस्मरणपथे निक्षिप्य वयं नवीनं जीवनं प्रारप्स्यामहे इत्यत्र कः धातुः धातु पूर्व आप्स्यामहे रभ धातु कः धातुः आरभते इति रूपं भवति खलु आरभते आरभेते
आरभन्ते कः धातुः रभ धातुः कः धातुः रभा धातुः तत्र रूपाणि भवन्ति रप्स्यते रप्स्येते रप्स्यन्ते इति लिट् लकारे कस्मिन् लकारे लिट् लिट् लकारे अत्र प्र इति उपसर्गः अस्ति कः उपसर्गः अस्ति प्रायति उपसर्गः अस्ति आङ् इति उपसर्गः अस्ति उपसर्गः अस्ति आङ्पूर्वकम् प्रभधातुः लिट् लकारः उत्तमपुरुषः बहुवचनम् एकवचन बहुवचन ज्ञातं निर्वचमहि सर्वं कुत्र निक्षिप्य स्मरणपथे निक्षेप्य अर्थात् सर्वं विस्मृत्य सर्वं किं कृत्य सर्वं विस्मृत्य वयं नवीनं जीवनं प्रारप्स्यामहे अर्थः स्पष्टः अस्ति पार्वती चिन्तितवती का चिन्तितवती पार्वती चिन्तितवती पार्वती चिन्तितवती यत् प्रायः परमेश्वरेण मम प्रार्थना श्रुता स्वीकृता च केन मम प्रार्थना श्रुता परमेश्वरेण मम प्रार्थना स्वीकृता च नवीनं वर्षं निमित्तीकृत्य मत्कृते प्रसन्नता पारावारं नाम किम् समुद्रो प्रसन्नतार समुद्रो प्रहर्षतायाः उपहारञ्च प्रायच्छन् सः द्वारी समुपस्थितः वर्तते ज्ञातम् अर्थ स्पष्टो आम् महोदय বুঝতে পেরেছো आम् महोदय कुत्रापि क्लेशः अस्ति वा नास्ति क्लेशः हम्म परीक्षा विषये कुत्रापि सन्देहः अस्ति वा नास्ति सन्देहः महोदय परीक्षायां किं किं लेखनीयं कथं लेखनीयं सर्वं स्पष्टमस्ति यत् प्रश्नम् आगमिष्यति तत् कथं किं पुनः वदतु एकवारं यत् कथात् प्रश्नम् आगच्छति तत् कथा किं स्क्रीन् मध्ये नव भवतीनां कृते तु प्रश्नानामेकं PDF प्रेष्यते खलु PDF आकारेण प्रश्नः प्रेष्यते तस्मिन् प्रश्ने सर्वं भविष्यति पङ्क्तिः भविष्यति अहं यान् पाठान् पाठितवान् खलु आम् तेभ्यः एव पाठेभ्यः काचित् पङ्क्तिर्भविष्यति तस्याः पङ्क्तेः केवलं 10 प्रश्नाः लेखनीयाः सन्ति प्रश्नाः समीचीनाः भवेयुः उत्तरमपि समीचीनं भवेत् प्रश्ने प्रमादः अस्ति चेत् अङ्कस्य कर्तनं भविष्यति ज्ञातम् सर्वं विचिन्त्य सम्यक् तत्र पर्यालोचनं कृत्वा तत्रः ध्यानेन लिखन्तु अतीव नाम तत्र प्रमादाः न भवेयुः यथा
तदर्थं प्रयत्नं क्रियन्ताम्। ज्ञातम्? आम्। एतत् कथं किं प्रश्नम् आगमिष्यति? आगन्तुमपि अर्हति, नागन्तुमपि अर्हति। तत्र तु केवलं यः प्रश्नकर्ता स एव जानाति, अन्य न कोऽपि जानाति। प्रश्नमध्ये कथं किं स्थास्यति? कथा स्थास्यति, परन्तु एषा कथा न स्थास्यति इति, स्थास्यति वा न स्थास्यति वा इति अहं न जानामि। एषा कथा अपि भवितुमर्हति, पूर्वतनीया कथा अपि भवितुमर्हति। ज्ञातम्? इतोपि कश्चन संशयः? परस्मिन् दिवसे अस्माकम् अन्तिमः वर्गः अस्ति खलु? परस्मिन् दिवसे वयं किञ्चित् अहं विषयं दास्यामि, तं विषयम् आश्रित्य सर्वैः किमपि वक्तव्यमस्ति। परीक्षायां प्रबन्धलेखनी अस्ति खलु, तदर्थं वयम् अभ्यासं कुर्मः। अहं साक्षात् विषयं दास्यामि, विषयं प्रदास्यामि, भवत्यः तं विषयम् आश्रित्य किमपि वदतु। विषयाः लौकिकविषयाः एव भवन्ति। अस्माकं प्रात्यहिकजीवने येषां व्यवहारः भवति, अस्माकं जीवनेन सह प्रत्ययः येषां सम्बन्धः भवति, ते एव विषयाः मया प्रदीयन्ते, भवन्तः वदन्तु। ज्ञातम्? आम् महोदय। आम्। अस्तु, धन्यवादाः सर्वेभ्यो, नमो नमः। अत्रैव विरमामि।